अधुना वयं द्वितीयपाठस्य एकं श्लोकं पठामः। श्लोकः अस्ति दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। अस्मिन् श्लोके वयं पश्यामः नाशस्तिस्रो एकं पदं वर्तते। यहाँ संधि है, अत्र संधि अस्ति। भोगो यहाँ भी संधि हुई है। यो यहाँ भी संधि हुई है, अत्रापि संधि अस्ति। गतिर्भवेत् अत्रापि संधिर्वर्तते। अर्थं स्पष्टीकर्तुं, अर्थ समझने के लिए, स्पष्ट करने के लिए हम थोड़ा संधि विच्छेद को भी करके देखते हैं। भोगो नाशस्तिस्रो गतयो, ये पूरा पद इस रूप में आएगा। भोगः नाशः तिस्रः गतयः। भोगः नाशः तिस्रः गतयः। यो न, यहाँ होगा यह न। गतिर्भवेत्, गतिः भवेत्। अत्र वयं पश्यामः विसर्गस्थाने ओ अभवत्, अत्र विसर्गस्थाने स अभवत्, अत्र विसर्गस्थाने ओ अभवत्, पुनः गतयः अत्रापि विसर्गस्थाने ओ अभवत्। अतः विसर्गस्थाने कुत्रचित् ओ अभवत्, कुत्रचित् स अभवत्। यो न ददाति, यह न ददाति, न भुङ्क्ते तस्य तृतीया गतिः भवेत्, हम ये देख चुके हैं। अत्र पुनः एक अस्माकं किञ्चित् अवधानं भवेत्। तिस्रः, अत्र के वर्णाः सन्ति? अहं किमर्थम् अत्र बलं यच्छामि, प्रायः जनाः यदि एवं वयं लिखितम् अस्ति, ते चिन्तयन्ति सत्र अस्ति, स्त्र इति वदन्ति। वस्तुतः अत्र स्त्र नास्ति, स्र अस्ति। अतः पश्यामः तिस्रः त इ स र अः। अत्रापि भुङ्क्ते, अत्रापि किञ्चित् द्रष्टव्यमस्ति। अत्र वर्तते क त ए, अतः सम्पूर्णं भविष्यति भ ओ ङ क त ए। अनेन प्रकारेण यदा वयं श्लोकं लिखामः, पदानि लिखामः, शब्दान् लिखामः, अनेकेषां वर्णानां परस्परं योगः भवति। व्यञ्जनानि भवेयुः, तदा संयुक्तव्यञ्जनम् इति वयं कथयामः। यथा अत्र क त सन्दर्भे अस्ति अथवा स र सन्दर्भे अस्ति। अधुना वयं प्रत्येकं पदं पृथक् पृथक् दृष्टवन्तः। यदि वयं पदच्छेदं कर्तुम् इच्छामः, तदा पश्यामः दानं भोगः नाशः तिस्रः गतयः भवन्ति वित्तस्य यः न ददाति न भुङ्क्ते तस्य तृतीया गतिः भवेत्। यदि वयम् अन्वयदृष्ट्या पश्यामः, अन्वयः भविष्यति। अहमत्र स्पष्टीकृतवान्। अन्वयः अर्थात् पदक्रमः। वित्तस्य तिस्रः गतयः भवन्ति। अत्र वयं श्लोके पश्यामः, अन्ते आसीत् गतयो भवन्ति वित्तस्य, परन्तु अत्र वयं लिखितवन्तः वित्तस्य तिस्रः गतयः भवन्ति। अन्यपि शैली अस्ति कि दानं भोगो नाशः तिस्रः गतयः वित्तस्य भवन्ति, अथवा वयम् इति मध्ये योजयित्वापि कर्तुं समर्थाः। परन्तु सरलतया भवतां कृते अधुना वयं चिन्तयामः, एषः क्रमः सम्यक् अस्ति। वित्तस्य तिस्रः गतयः भवन्ति, दानं भोगः नाशः। अत्र भवन्तः द्रक्ष्यन्ति कोष्ठक मध्ये च लिखितमस्ति।
च वर्णः इति लिखितः। यद्यपि अत्र न दृश्यते, अतएव अनेकवारम् अतिरिक्त वर्णानां शब्दानां पदानाम् अपि आवश्यकता भवति। तदा वयम् अध्याहारम् अर्थात् आनयामः, तदा वयं कोष्ठक मध्ये लिखामः। कोष्ठक मध्ये लिखामः किमर्थं? स्पष्टीकर्तुं यत् इदं पदं यद्यपि श्लोके न अस्ति, परन्तु अर्थस्पष्टीकरणार्थम् अस्य आवश्यकता भविष्यति। तदर्थं वयम् अत्र च लिखितवन्तः। यः न ददाति न भुङ्क्ते तस्य तृतीया गतिः भवेत्। तस्य कस्य कस्मिन् सन्दर्भे चर्चा आसीत्? वित्तस्य। तस्य अर्थात वित्तस्य इति भावः तत्र भविष्यति। वयम् अर्थं स्पष्टीकरिष्यामः। तो क्या बनता है इसका? वयं प्रायः पश्यामः अस्माकं जीवने यदि अस्माभिः सह धनम् अस्ति, वयं प्रायः धनस्य उपयोगं कथं कुर्मः? वयं स्वकृते व्ययं कुर्मः, अथवा तस्य नाशः भिन्नप्रकारेण भवति, अथवा वयम् अन्येभ्यः यच्छामः। कोऽपि कथयति, श्लोककारः वदति, यदि वयं चिन्तयामः कोऽपि जनः व्ययमपि न करोति, दानमपि न यच्छति, तदा किं भविष्यति? नाशः भविष्यति, अर्थात् धनस्य नाशः भविष्यति। एषः भावः अत्र उक्तः वर्तते। अतएव उक्तमस्ति वित्तस्य तिस्रः गतयः भवन्ति। धनस्य तिस्रः गतयः, तीन प्रकार की गतियाँ। तिस्रः गतयः, तीन प्रकार की गतियाँ भवन्ति, होती हैं। धनस्य व्यवहारः त्रिप्रकारकः। त्रिप्रकारकः धनस्य व्यवहारः। किं किं? दानम् अर्थात यदा कदा वयं धनस्य दानं कुर्मः, अन्येभ्यः यच्छामः, अथवा भोगः, वयं धनस्य उपयोगं कुर्मः, अथवा स्वयमेव धनं नष्टं भवति, चोरितं भवति अथवा किमपि अन्यत् भवेत्, परन्तु प्रायः नष्टं भवति इति चिन्तितं। तदा उक्तमस्ति यह न ददाति, जो नहीं देता, अर्थात यह दानं न करोति, अन्येभ्यः न यच्छति, न भुक्ते, न तस्य उपयोगं करोति, स्वजीवनस्य कृते अपि तस्य धनस्य उपयोगं न करोति, तदा किं भविष्यति? तृतीया गति। तृतीया गति का आसीत्? दानं प्रथमा गति, भोगा द्वितीया गति, नाशः तृतीया गति, अर्थात तदा नाशः भविष्यति। अतएव अस्माभिः किं करणीयं? धनस्य उपयोगः करणीयः, अथवा अन्येषां कृते धनस्य दानं करणीयम्, अन्यथा धनं तु नष्टं भविष्यति। अतः अस्माकं जीवने धनस्य केन प्रकारेण व्यवहारः भवति इति तत्र उक्तं वर्तते कि धनं नष्टं भवति यदि वयं तस्य धनस्य उपयोगं न कुर्मः, अथवा अन्येषां कृते न यच्छामः। अतएव यदि वयं चिन्तयामः धनस्य रक्षणं भवेत्, तदा अन्येभ्यः दास्यामः, अथवा धनस्य उपयोगं करिष्यामः। अधुना वयं द्वितीयपाठस्य द्वितीयं श्लोकं पठामः। श्लोकः अस्ति व्यसनानन्तरं सौख्यं स्वल्पमप्यधिकं भवेत्, काषाय रसम् आसाद्य स्वाद्वीवतीव अम्बु विन्दते। अत्र अस्मिन् श्लोके कानि कानि पदानि सन्ति? तस्मात् पूर्वं वयम् एकवारं सन्धियुक्तानि पदानि पश्यामः। यथा व्यसनानन्तरम्, अत्र पदद्वयं तत्र वर्तते। एकमस्ति व्यसन, पुनः अनन्तरम्, अत्र संधिः अभवत्। एवमेव स्वल्पमप्यधिकम्, अत्र स्वल्पम् अपि संयोगः अस्ति, अत्र पुनः अधिकं, तो स्वल्पम् अपि अधिकं। पुनः काषाय रसमासाद्य,
काषाय रसम आसाद्य। अत्रापि काषाय रसम पदद्वयं तत्र वर्तते, शब्दद्वयं तत्र वर्तते। पुनः अत्र पश्यन्तु, स्वादु अतीव अम्बु, स्वादु अतीव अम्बु। यदि वयं पदच्छेदं कुर्मः अधुना, तदा किं किं भविष्यति? व्यसनानन्तरं, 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 तत्र व्यसन अनन्तरं समासः अस्ति अत्र, तो मिलित्वा वदिष्यामः व्यसनानन्तरं। सौख्यं स्वल्पम् अपि अधिकं भवेत् काषाय रसम्। अत्रापि काषाय रसम् आसाद्य स्वादु अतीव अम्बु विन्दते। यदि वयम् अन्वयं कुर्मः, अर्थात् अर्थदृष्ट्या यदि वयम् एकं क्रमं पश्यामः, तदा भवति व्यसनानन्तरं स्वल्पम् अपि सौख्यम् अधिकं भवेत्। यथा उदाहरणरूपेण तत्र आगतमस्ति, काषाय रसम् आसाद्य अम्बु अतीव स्वादु विन्दते। अत्र स्थानद्वये वयम् अर्थमपि पश्यामः। व्यसन अनन्तरं, व्यसनानन्तरम्, अत्र भावः अस्ति दुःख पश्चात् इति, दुःखस्य पश्चात् इति। अम्बु जलम्, कः भावः? तत्र किञ्चित् पूर्वम् एक संक्षिप्त भूमिकां पश्यामः, तत्पश्चात् अर्थं द्रक्ष्यामः। वयं प्रायः जीवने पश्यामः, मनुष्याणां जीवने दुःखानि आगच्छन्ति एव, तत्पश्चात् किञ्चित् अपि यदि सुखम् आगच्छति, जनाः आनन्दम् अनुभवन्ति। हम प्रायः देखते हैं कि लोगों के जीवन में जब बहुत दुख आ जाते हैं, फिर थोड़ा सा भी अगर सुख प्राप्त होता है तो बहुत अच्छा लगता है। जैसे हम देखते हैं, कोई कसैली वस्तु हम खा लें, जैसे आंवला आदि हम खा लें और फिर जल पिएं, तो कसैला था, थोड़ा कटु था, लेकिन उसके बाद जब जल पिया तो जल बहुत स्वादिष्ट लगता है। इस उदाहरण से समझाने का प्रयास किया है कि दुखों के बाद थोड़ा सा भी सुख बहुत अधिक सुख प्रतीत होता है। जैसे कसैले पदार्थ के बाद, उसे खाने के बाद पानी बहुत मीठा सा, अच्छा सा, बढ़िया स्वाद वाला लगता है। सह भावः अत्र उक्तः। अत्र पश्यामः कि व्यसनानन्तरं दुःखानां पश्चात् स्वल्पमपि न्यूनमपि सौख्यं सुखम अधिकं भवेत् प्रतीयते। अधिकमेव दृश्यते, अधिकमेव प्रतीयते। यथा जैसे काषाय रसम कसैली वस्तु इति, हिन्द्यां वयं कथयामः कसैला। कषाय रसम यदा वयं खादामः किञ्चित् कटु अनुभूयते, परन्तु तत्पश्चात् आसाद्य प्राप्य अम्बु जलम अतीव अत्यधिकं स्वादु विन्दते। स्वादु इति स्वादिष्टं भवति। विन्दते यद्यपि प्राप्तार्थे तत्र भवति, अत्र भावः अस्ति कि अनुभूयते। काषाय रसं यदा वयं स्वीकुर्मः, तत्पश्चात् जलं पिबामः, जलं स्वादिष्टम् इति प्रतीयते। तथैव अस्माकं जीवने अनेकानि दुःखानि आगच्छन्ति, परन्तु तत्पश्चात् न्यूनमपि यदि सुखम् आगच्छेत्, वयं बहु अधिकं सुखम् अनुभवामः इति अस्य श्लोकस्य भावः।